ओम श्री गुरुभ्यो नमः। श्री स्टार्ट। ओम ओम श्री गुरुभ्यो नमः। श्री कृष्णाय परमात्मने नमः। श्री कृष्णाय कृष्ण कृष्णाय परमात्मने परमात्मने नमः। नमः। श्रीमद् भगवद गीता श्रीमद् भगवद गीता अथ द्वितीयोऽध्यायः। अथ अथ द्वितीयो द्वितीयो द्वितीयोऽध्यायः। द्वितीयोऽध्यायः द्वितीयोऽध्यायः। द्वितीयोऽध्यायः सांख्ययोगः। सांख्य सांख्य योगः। योगः योगः। योगः। Okay, now we are practicing 37th shlokam. ओके। हतो वा हतो वा प्राप्स्यसि प्राप्स्यसि स्वर्गम्। स्वर्गम्। हतो वा प्राप्स्यसि स्वर्गम्। हतो वा प्राप्स्यसि स्वर्गम्। 3 times. Okay. ओके। हतो वा प्राप्स्यसि स्वर्गम्. हतो वा प्राप्स्यसि स्वर्गम्। 3 times you say. ओके। हतो वा प्राप्स्यसि स्वर्गम्। हतो वा प्राप्स्यसि स्वर्गम्। हतो वा प्राप्स्यसि स्वर्गम्। Very good. जित्वा वा जित्वा वा जित्वा वा भोक्ष्यसे भोक्ष्यसे जित्वा वा भोक्ष्यसे महीम्। महीम्। जित्वा वा भोक्ष्यसे महीम्। जित्वा वा भोक्ष्यसे महीम्। 3 times. ओके। जित्वा वा भोक्ष्यसि महीम्। जित्वा वा भोक्ष्यसे महीम्। जित्वा वा भोक्ष्यसे महीम्। Good. हतो वा प्राप्स्यसि स्वर्गम्। हतो वा प्राप्स्यसि स्वर्गम्। जित्वा वा भोक्ष्यसे महीम्. जित्वा वा भोक्ष्यसे महीम्। We will say the entire line. It is straight. ओके। हतो वा प्राप्स्यसि स्वर्गम्। जित्वा वा भोक्ष्यसे महीम्. 3 times. ओके। हतो वा प्राप्स्यसि स्वर्गम्। जित्वा वा भोक्ष्यसे महीम्। हतो वा प्राप्स्यसि स्वर्गम्। जित्वा वा भोक्ष्यसे महीम्। हतो वा प्राप्स्यसि स्वर्गम्। जित्वा वा भोक्ष्यसे महीम्। तस्मादुत्तिष्ठ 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 तस्मादुत्तिष्ठ। दुत्तिष्ठ. ठ sound should be ओके। heard. तस्मादुत्तिष्ठ तस्मादुत्तिष्ठ कौन्तेय. कौन्तेय। Okay. These 3 times we'll say तस्मादुत्तिष्ठ कौन्तेय. तस्मादुत्तिष्ठ कौन्तेय. तस्मादुत्तिष्ठ कौन्तेय। तस्मादुत्तिष्ठ तस्मादुत्तिष्ठ कौन्तेय. कौन्तेय। 3 times. तस्मादुत्तिष्ठ कौन्तेय। तस्मादुत्तिष्ठ कौन्तेय। तस्मादुत्तिष्ठ कौन्तेय। युद्धाय युद्धाय कृतनिश्चयः. कृतनिश्चयः। युद्धाय कृतनिश्चयः. युद्धाय कृतनिश्चयः। कृतनिश्चयः. कृतनिश्चयः। कृतनिश्चयः. कृतनिश्चयः। युद्धाय कृतनिश्चयः. युद्धाय कृतनिश्चयः. कृतनिश्चयः। कृतनिश्चयः. कृतनिश्चयः। युद्धाय कृतनिश्चयः.
युद्धाय कृतनिश्चयः 3 times. युद्धाय युद्धाय कृतनिश्चयः. कृतनिश्चयः Uh, युद्धाय कृतनिश्चयः युद्धाय कृतनिश्चयः Another 2 times. युद्धाय कृतनिश्चयः युद्धाय कृतनिश्चयः Okay. तस्मादुत्तिष्ठ कौन्तेय. तस्माद् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः. युद्धाय कृतनिश्चयः Now we'll say the entire line. ओके तस्मादुत्तिष्ठ कौन्तेय. तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः. युद्धाय कृतनिश्चयः तस्मादुत्तिष्ठ कौन्तेय. युद्धाय कृतनिश्चयः. तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः युद्धाय कृतनिश्चयः. युद्धाय is not required. ओके युद्धाय कृतनिश्चयः. युद्धाय कृतनिश्चयः तस्मादुत्तिष्ठ कौन्तेय. युद्धाय कृतनिश्चयः. तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः तस्मादुत्तिष्ठ कौन्तेय. युद्धाय कृतनिश्चयः. तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः युद्धाय कृतनिश्चयः. युद्धाय कृतनिश्चयः Very good. Now we'll say the entire श्लोक shloka. ओके हतो वा प्राप्स्यसि स्वर्गम्. हतो वा प्राप्स्यसि स्वर्गम् जित्वा वा भोक्ष्यसे महीम्. जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय. तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः. युद्धाय कृतनिश्चयः It is stretch. We'll say try to repeat 3 times. Okay. the हतो entire वा thing the entire हतो thing right Okay. okay हतो वा प्राप्स्यसि स्वर्गं. जित्वा वा भोक्ष्यसे महीम्. तस्मादुत्तिष्ठ कौन्तेय. युद्धाय कृतनिश्चयः. हतो वा प्राप्स्यसि स्वर्गम् जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः युद्धाय कृतनिश्चयः. युद्धाय कृतनिश्चयः हतो वा प्राप्स्यसि स्वर्गं. जित्वा वा भोक्ष्यसे महीम्. तस्मादुत्तिष्ठ कौन्तेय. युद्धाय कृतनिश्चयः. हतो वा प्राप्स्यसि जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः 2 more times. हतो वा प्राप्स्यसि स्वर्गम् जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्ध्या युद्धाय युद्धाय कृतनिश्चयः हतो वा प्राप्स्यसि स्वर्गम् जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्ध युद्धया युद्धाय कृतनिश्चयः युद्धाय युद्धाय कृतनिश्चयः. कृतनिश्चयः युद्धाय कृतनिश्चयः. युद्ध युद्धाय कृतनिश्चयः. युद्धाय कृतनिश्चयः One more time. ओके I will say and you repeat, then it's enough. ओके हतो वा प्राप्स्यसि स्वर्गं. जित्वा वा भोक्ष्यसे महीम्. तस्मादुत्तिष्ठ कौन्तेय. युद्धाय कृतनिश्चयः. हतो वा प्राप्स्यसि स्वर्गम्
जित्वा वा भोक्ष्यसे महीम् तस्मदुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः Very good. Okay. Om Sarvashloka Akshara Dosha Nivaranam Etat Phalam Shri Krishna Padara Vindarpanamastu Harihi Om Hari Om Tatsat. हरि ओम